बाजू अजिंक्य जगदीश चांडक पहिला पंडित, यश अभय ओहरा दुसरा पंडित, आकाश नितीन दोशी तिसरा पंडित, अतुल गिरीश गोसावी पाचवा पंडित. अनिकेत पांडुरंग वागचौरे सेनापती, अक्षय अशोक पठारे सैनिक, तनुज मारुती शिंदे सैनिक, ओम प्रकाश शंकरराव बर्पे सैनिक, मनीष रमेश निचळ सैनिक, कुणाल रमेश भळगड द्वारपाल, सूरज अशोक खतोडे सैनिक, चिन्मय कैलास आपरे सैनिक. सादर करत आहे मक्षिका वधम संस्कृत नाटिका दिगंबर गणेश सराफ विद्यालय. सर्व स्पर्धकांना आणि संघांना विनंती आहे की जे जे या ठिकाणी नाट्यप्रवेश सादर होणार आहेत त्यांचं स्क्रिप्ट या ठिकाणी आणून द्यायचे परीक्षक. किम महाराज. पंडित जनः अद्य तु दशमः दिवसः. मक्षिका एका महाराजस्य मक्षिकायाम् उपविशति. प्रश्नं करोति. सः कः? युष्माकं निष्कर्षः अस्माकं व्यूहरचनः सर्वं विफलं जातम्. अधुना त्वरताम् अन्तिमं निश्चितं निर्णयं ददतु भवन्तः. अहं गच्छामि. विचित्रमेव. विघ्नः अस्ति. अशुभं वर्तते. संकटमस्ति. सत्यम्. अनिष्टमेव अस्ति. सत्यम्. एका मक्षिका राजप्रसादं प्राविशति. महाराजस्य नासिकायां उपविशति. गन्तुं न शक्या. प्रारभूत तथापि सा उद्यते. पुनः तत्र आगम्य उपविशति. सा मक्षिकायां उत्सव नास्ति. सा मक्षिका सा तु भक्षिका. वयं श्रेष्ठाः पंडिताः. मक्षिका संवारकाः. तेन वयं चण्डः अभवाम. ते मक्षिके त्वं का असि? त्वं कापि भवतु. अस्माकम् एतावत् शृणु. वयं दद्मः तुभ्यम्. अस्माकं प्रियाः नासिकाः
उत्तुंगा रक्तवर्णश्च तासां परियुक्तमिष यदिच्छसि तत्कुरु किमितु अस्माकं महाराजस्य नाटकां त्यज कः निर्णयः स्वीकृतः किमपि ज्ञातुं न शक्नोमि किमपि स्पष्टं न भवति कापि गूढता वर्तते अद्भुतं विद्यते हे प्रधान भो वरिष्ठमस्ति अस्तु तथा शृण्वन्तु मम अन्तर्ज्ञानेन एकः मार्गः दर्शितः तद्वदति सा मक्षिका नास्ति स्वस्ति सन्तप्तात्मा तद्वदति आत्मानं शान्तमेव कुर्यात् सर्वदा सत्यं तद्वदति बहिः नरस्य आवश्यकः उत्तममेव तद्वदति बहिः पण्डितस्य आवश्यकः तद्वदति पंडिता एव चिन्तयन्तु विश्वस्तु काबली भवति इति तद्वदति सर्वेषां विचारः एक एव आवश्यकः तथा अन्यथा बलिः सर्वेषां भविष्यति एव कः निर्णयः अस्ति तद् वदन्तु अहं शीघ्रं गत्वा आगच्छामि एव जीवनं हितकारकं मम जीवनं हितकारकं महत्त्वपूर्णं मम जीवनं हितकारकं महत्त्वपूर्णम् आवश्यकं मम जीवनं हितकारकम् इष्टं महत्त्वपूर्णम् आवश्यकं मम जीवनम् अपि हितकारकं महत्त्वपूर्णम् आवश्यकम् अस्तु अस्तु अहं ज्येष्ठः मम कार्यं श्रेष्ठं मयापि बहु कार्यं कृतं दिव्यज्ञाने अस्मि अहं राज्ञा माता भगिन्या शालकस्य शाला अस्मि अस्तु अस्तु मम कार्यं श्रेष्ठं शान्तं भवन्तु सावधानं सावधानम् अपसरन्तु सर्वे अपसरन्तु परस्पराणां प्राणान् ग्रहीतुं प्रवृत्तः तस्यापि कर्णास्तु युष्मान् किन्तु युष्माकं शिरच्छेदः कर्तुम् अधिकारी अस्ति अस्मात् सविदे मा विवेत् युष्मभ्यं जीवदानं दीयते किन्तु भवन्तः अस्मभ्यं किं यच्छन्ति यदिच्छन्ति तदास्यामः मानं दद्मः वा दानं दद्मः वा दानं दद्मः प्रधानजी वा राजपदं दद्मः न न न इयं राजपदस्य किमपि आवश्यकता नास्ति तत्तु दासीपुत्रः प्राप्नोत् इति मम इच्छा अस्ति दासीपुत्रस्य उपरि ज्येष्ठमहाराजस्य प्रीतिः आसीत् तस्य अवहेलनया ज्येष्ठमहाराजस्य आत्मा बहु सन्तुष्टः अस्ति सत्यं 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 तथैव भविष्यति इति अस्माकमपि इच्छा अस्ति त्वं सिंहासनमाधिष्ठन्तु अनुमतिं दीयताम् अस्ति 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 अस्माकं अनुमतिः वर्तते एव क्षत्रिय कुलवतंसः महाराजाधिराजः सिंहासनाधीश्वरः टकटेश्वरस्य प्रपुत्रः टकटकेश्वरस्य सुपुत्रः मक्षिकानगराधिपतिः महाशूरः कटेश्वरः आगच्छन् अस्ति किं महाराज गौतममुनादिगन्धिं स्थापितं महाराज औषधं मक्षिका वधस्य औषधं तेन दत्तम् औषधं डॉक्टर महोदयेन डॉक्टर कहेशा महाराज डॉक्टर नाम राजवैद्य तेन दत्तं मेडिसिन न न न न औषधं मेडिसिन नाम औषधं दत्तम् मेडिसिन इति औषधस्य नाम वर्तते न महाराज मेडिसिन इति आङ्ग्लशब्दस्य अर्थः औषधमिति अस्तु अस्तु तेन किं भविष्यति सा यदि नासिकायाम् उपरि उपविशति तदा एव मरिष्यति सा
सा अरे जा का महाराज मक्षिका सायदिलासिका अनुपशती दाखवून मरिष्यती वेदना औषधेना मम नासिकायां वेदना भवन्ति मक्षिका संहारानन्तरमेव सा वेदना विरमिष्यते पश्चात् उपविष्टः महाराज उपविशतु स्थानं क्रियते तदौषधं खादितं तस्य रोचितं वरदान पश्चात् इदानीं सा मम नासिकां नृत्यं करोति अधुना न तृष्णीं स्थातुं शक्नोमि तस्य करिष्यामि हे वरदान मम खड्गमासिकस्य किमर्थम् आवृतम् हे वरदान बहुधा नासिका अस्ति महाराज तदा सा मक्षिका तस्योपरि किं न पश्यति किमपि ज्ञातुं न शक्नोमि अहं महाराज किमपि ज्ञातुं न शक्नोमि हे वरदान किं महाराज पंडितां नासिका सन्ति अहं सन्ति महाराज तर्हि एषा मक्षिका तस्योपरि किं न पश्यति न जानामि अहं महाराज न जानामि हे वरदान अस्माकं राज्यस्य प्रजा कति अस्ति प्रजा आम् एकः द्वां त्रयः पञ्चम शतकोटि महाराज शतकोटि तान् प्रजाजनां नासिका सन्ति आम् सन्ति महाराज तदा इयं मक्षिका तासाम् उपरि किं न पश्यति किमपि स्पष्टं न भवति महाराज किमपि स्पष्टं न भवति भवान् मक्षिकावधस्य योजना कृतवान् का योजना अस्ति वदतु सर्वासां प्रजानां नासिकायाम् उपरि स्थापितं च पण्डितानां नासिकायाम् उपरि मत्स्यगन्धस्य लेपनं कृतम् इतोपि एव मम नासिकायाम् उपरि मधुलेपनं कृतं तथा प्रामुख्येन प्रचिराविष्टा स्वच्छतां कृतां कैः अस्माकं सैन्यैः महाराज कुत्र राजभवनं परितः तथापि सा मम नासिकायां न त्यजति सैनिकाः कुत्र वर्तन्ते बहिस्तः किं कुर्वन्तः सन्ति महाराज अस्वच्छतां सैनिकान् प्रेषयतु किमर्थं महाराज मक्षिकायाः वधं भवतु इदानीमेव मक्षिकायाः वधं भवतु एव राज्यपयति महाराज राज्यपयति सेनापति आगच्छतु सेनापति धन्यवाद सर्वेषां सहकार्येण अहं राजा अभवम् तदा अहं महाराजेन मक्षिकायाः वधः कृतः महाराजेन मक्षिकायाः वधः कृतः धन्यवाद अधुना सभा समाप्ता श्वः पुनर्मिलामः वयं गच्छामः